हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य पञ्चमं दिनम्। अस्तु, अग्रिमश्लोकः। भारतामृतसर्वस्वं विष्णोर्वक्त्रात् विनिसृतं गीतागङ्गोदकं पीत्वा पुनर्जन्म न विद्यते. Okay, so this has some little grammatical information. Let's talk about it. अस्तु, अत्र अन्वयः समीचीनतया उक्तः. सो विष्णोः वक्त्रात् विनिसृतं गीतागङ्गोदकं भारतामृतसर्वस्वं पीत्वा स्थितस्य पुनर्जन्म न विद्यते इति अन्वयः। तत्र विषयः कः इत्युक्ते अत्र कश्चन व्याकरणविषयः अस्ति। अत्र वस्तुतः कर्तृपदं तु पुनर्जन्म एव कर्तृपदं। पुनर्जन्म न विद्यते, पुनर्जन्म न भवति इति अर्थः। तत्र पुनः जन्म न भवति, अत्र पुनर्जन्म इति एकं पदम् अस्ति, तत्र पुनः जन्म न भवति। अत्र कर्तृपदं जन्म एव कर्तृपदं भवति। इदानीं त्वा प्रत्ययप्रयोगे सर्वदा समानकर्तृषु एव त्वा प्रत्ययः भवति इति अस्माभिः दृष्टं त्वा प्रत्ययपठनवेलायाम्। अत्र पीत्वा इति त्वा प्रत्ययान्तपदं। तेन पानक्रियायाः तथा अत्र मुख्यक्रिया यद् वेदनमस्ति तस्यापि समानकर्तृता भवेत्, तदानीमेव वाक्यं समीचीनं भवति। अतः पीत्वा इत्यस्य कर्ता अत्र भिन्नः वर्तते कश्चन। पुनः जन्म अत्र विद्यते इत्यस्य कर्ता तु जन्म वर्तते। अत्र भिन्नकर्तृता वर्तते इति कारणेन तत्र अध्याहारः करणीयः मध्ये स्थितस्य इति। अतः पीत्वा स्थितस्य कस्यचित् पुरुषस्य पुनः जन्म न विद्यते इति अन्वयः, सम्पूर्ण अन्वयः भवति। तदानीं पीत्वा इत्यस्य कर्तृत्वं तु कस्यचित् पुरुषस्य भवति, तथा विद्यते इत्यस्य कर्तृत्वं तु अत्र जन्मनि भवति। इदानीं पुनः भारतामृतसर्वस्वम् इत्यत्र समासविग्रहः कथं भवति? भारत एव अमृतं भारतामृतं सर्वं स्वं सर्वस्वं भारतामृतमेव सर्वस्वं भारतामृतसर्वस्वम्। अर्थः ओके, भारतमेव अवगतमिति मन्ये। अस्तु, अत्र स्वम् इत्यनेन तत्र श्रीः अथवा धनं सम्पत् इति अर्थः भवति। आम्, एकनिमिषं, भारतामृतशब्दस्य विग्रहः कः दर्शितः भवत्या? भारतमेव अमृतं, भारतम् इति अमृतं। तत्र विग्रहः ज्ञातव्यः चेत् अग्रे आगन्तव्यं। विष्णोः वक्त्रात् विनिसृतं, तस्य अर्थः कः? यत् विष्णोः वक्त्रात् आगतम् इति अर्थः। इदानीं भारतामृतं तत्र कथं सङ्गच्छति? भारतं विष्णोः वक्त्रात् आगतं वा, भारतस्य कश्चन भागः विष्णोः वक्त्रात् आगतः वा? आम्, भारतस्य कश्चन अंशः एव तस्य वक्त्रात्। तर्हि तत्र कः समासः भवति भारतामृतम् इत्यत्र? इदानीम् अत्र भारतमेव अमृतं न भवति, तर्हि तथा भवति चेत् सम्पूर्णं भारतं विष्णुना उक्तम् इति भवति। भारतस्य अमृतं भारतामृतं, भारतामृतमेव सर्वस्वं, तत् विष्णोः वक्त्रात् विनिसृतम्। So this is where we need the anvaya proper, and if you know proper meaning, we'll be able to identify the right samasas. So if you take a wrong samasa, it gives almost wrong. Astu, agre Gita Gangodakam tatra samasah katham bhavati? गीता एव गंगा, गीता गंगा, तस्य उदकं गीता गंगोदकं, सॉरी तस्याः उदकं, गीता गंगायाः उदकं। तथापि वक्तुं शक्यते। अन्यथा अपि गङ्गायाः उदकं गङ्गोदकं, गीता एव गङ्गोदकं, तथापि शक्यते, उभयतः शक्यते। अस्तु, इदानीम् अर्थः स्पष्टः इति मन्ये। सो विष्णोः वक्त्रात् विनिसृतं गीता गङ्गोदकं भारतामृतसर्वस्वं
पीत्वा स्थितस्य कस्यचित् पुरुषस्य पुनः जन्म न विद्यते. I think this is very good enough to get the तात्पर्यम्. पुनः श्लोकः भारतामृत सर्वस्वं विष्णोर्वक्त्राद्विनिसृतं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते. अत्र इतोपि कश्चन विषयः. अत्र सर्वस्वशब्दस्य अपि विग्रहः चिन्तनीयः भवति. अत्र कथम् इत्युक्ते सर्वं स्वम् इति कर्मधारयः भवितुम् अर्हति. अन्यथा अपि तस्य विग्रहः भवितुम् अर्हति. सर्वेषां स्वम् इत्यपि भवितुम् अर्हति. सो भारतामृतं गीताशास्त्रं तु सर्वेषां सम्पदस्ति इत्यस्मिन् अर्थे अपि तद् भवितुम् अर्हति. गीताशास्त्रमेव सर्वा सम्पत् इत्यपि तत्र अर्थः भवितुम् अर्हति. अस्तु, thank you all for watching this video online. If there are any questions or clarifications, you can post them on the comment section below. And if you are interested to join the live sessions and if you meet the prerequisites of the course, you can register for the course from the link in the description. If you like this video, please like and share this video with others. And धन्यवादः. वयं पुनः मिलिष्यामः.